जीवितार्थांश्च निरन्तरम् अहं भजे। कुत्र आरम्भणीयम्? नडु इडाभक्षणस्य प्रतिपत्तिकर्मविषये चिन्त्यमानं वर्तते। तत्र काचन शङ्का, उपयुक्तस्य आकीर्णकरता निवर्तकं कर्म प्रतिपत्तिकर्म इति अस्माभिः उक्तम्। उपयुक्तस्य आकीर्णकरता निवर्तकं कर्म प्रतिपत्तिः नाम यस्य उपयोगः समाप्तः तदनन्तरं तत् कुत्रचित् विहितदेशे प्रक्षेपणीयम्। उपयुक्तस्य विहितदेशे प्रक्षेपः प्रतिपत्तिः। तत्र उदाहरणत्रयम् एतैः दत्तं। यथा इडाभक्षण कृष्णविषाणाप्रासन चतुरवत्तहोमादिकम्। आरम्भे इदं सर्वं किम् इति वदामि। इडाभक्षणं नाम इडा नाम पुरोडाशः। इडा नाम पुरोडाशः। इडाभक्षणं पुरोडाशम् उपयुज्य होमः समाप्यते। तत्र क्लेशो नास्ति। पुरोडाशम् उपयुज्य खलु होमः क्रियते, किन्तु सर्वोऽपि पुरोडाशः अग्नौ न स्थाप्यते। किञ्चित् पुरोडाशः हुतशेषरूपेण भवति। तस्य पुरोडाशस्य भक्षणं विहितमस्ति। यजमानपञ्चमाः इडां भक्षयन्ति। यजमानः इति पञ्च ऋत्विजः, पत्नी, एते सर्वे मिलित्वा हुतस्य शेषं भक्षयन्ति। तर्हि विहितदेशे उपयोगः समाप्तः। पुरोडाशस्य यागे उपयोगः समाप्तः। इदानीं सः पुरोडाशः किं कर्तव्यः? विहितदेशे प्रक्षेप्तव्यः। विहितदेशं मुखमेव, तत्र प्रक्षेपः क्रियते, तत् भक्षणं क्रियते। भक्षणम् इति प्रतिपत्तिः, उपयुक्तस्य पुरोडाशस्य संस्कारः। यथा निर्माल्यपुष्पस्य पादस्पर्शरहितस्थले प्रक्षेपः क्रियते, तद्वत् उपयुक्तस्य संस्कारः प्रतिपत्तिः इति अस्ति। कृष्णविषाणाप्रासनम् इति अन्यत्। कृष्णविषाणा इत्युक्तौ कृष्णमृगस्य शृङ्गः। कृष्णमृगस्य, मृगः नाम हरिणः, तस्य कृष्णमृगस्य शृङ्गः कृष्णविषाणा इति शब्देन उच्यते। तत्र यजमानः दीक्षितः भवति। सोमयागे दीक्षां स्वीकरोति। अवगतं वा? यजमानः दीक्षां स्वीकरोति। यजमानः एव दीक्षितः इति उच्यते। सोमयागसमाप्तिपर्यन्तं दीक्षाकालः अनुवर्तते। सोमयागस्य दिनचतुष्टयं प्रयोगः इति चिन्तयामः। दिनपञ्चकं वा भवति कदाचित्। तत्र प्रथमदिनस्य वा प्रथमदिनस्य मध्याह्ने एव दीक्षा आरभ्यते। यजमानं दीक्षयन्ति, अध्वर्युः दीक्षयति। स्वीकृतदीक्षः शिवदीक्षा न, अन्यः सोमयागार्थं काचन अन्या दीक्षा। सः दीक्षितः यजमानः किं करोति? दीक्षितस्य केचन नियमाः सन्ति। तत्र स्नानं नागच्छति। दीक्षितस्य इदम् अन्यत् किमस्ति, इदं दीक्षाकाले वपनादिसंस्काराः भवन्ति, बहु संस्काराः भवन्ति इति एवं चिन्तयामः। दीक्षाकाले कण्डूयनं नाम किम्? इदं क्रियते किल, इड्चिङ्ग्, तदानीम् इदं कण्डूयनम् इति शब्देन उच्यते संस्कृते। कण्डूयनं नखेन न कर्तव्यं, कृष्णविषाणया कण्डूयते इति वचनं। कृष्णमृगस्य शृङ्गेनैव कण्डूयनं कर्तव्यं चेत्, विहितमस्ति कर्तव्यमिति न, कण्डूयनस्य अपेक्षा अस्ति चेत् तत् कण्डूयनं नखेन न कृष्णविषाणया इति अस्ति। कृष्णमृगः इति हरिणस्य विशेषः। हरिणस्य कश्चन जातिविशेषः। तस्य शृङ्गेन कण्डूयनं कर्तव्यम्। अनन्तरं नीतासु दक्षिणा भवति। माध्यन्दिने सवने नाम नाम स्तुत्यादिवसः इति भवति। सोमयागः वास्तविकसोमयागः नाम सोमप्रयोगः एव एतावत् भवति। सोमरसस्य आहुति दीयते 3 सवनेषु। अग्रिमदिने पशुयागः भवति, अनन्तरं स्तुत्यादिवसः भवति। स्तुत्यादिवसे सोमरसस्य आहुतयः भवन्ति। तत्र प्रातःसवनं, माध्यन्दिनसवनं, तृतीयसवनम् इति भवति। माध्यन्दिने सवने दक्षिणादानं, ऋत्विजां दक्षिणादानं तदानीं भवति। अवगतं वा? दक्षिणादानसमाप्त्युत्तरं कृष्णविषाणा प्रास्यति। प्रासनं नाम प्रक्षेपः।
कुत्र प्रक्षेपः? चात्वाले कृष्णविषाणां प्रास्यति इति वचनं। चात्वालः नाम आहवनीय अग्निः, नाम त्रयः अग्नयः भवन्ति, वेदिः, सदोमण्डपः भवति। सदोमण्डपस्य पुरस्तात् कश्चन भूमौ खननं कृत्वा कश्चन प्रदेशः क्रियते, तत्र कृष्णविषाणा प्रक्षेपः कर्तव्यः। तर्हि उपयुक्तस्य कृष्णविषाणा इति द्रव्यस्य दीक्षा न समाप्ता, दीक्षानन्तरमपि समाप्यते, किन्तु इतः परं कृष्णविषाणायाः अपेक्षा नास्ति। कण्डूयनं भवति चेत् केनचित् प्रकारेण कर्तुं शक्यते। दीक्षा समाप्तिपर्यन्तमिति न, दीक्षारम्भतः दक्षिणादानपर्यन्तं यजमानस्य कण्डूयनापेक्षा अस्ति चेत् कृष्णविषाणया कण्डूयनं कर्तव्यं। दक्षिणादानसमाप्त्युत्तरं कृष्णविषाणां चात्वाले, चात्वालः इति कश्चन प्रदेशः, यत्र आहवनीय अग्नेः सदोमण्डपस्य च मध्ये कश्चन प्रदेशः भवति, तत्र कृष्णविषाणा प्रासनम्। उपयुक्तस्य संस्कारः किल, विहितदेशे प्रक्षेपः। द्वितीयम् उदाहरणं। तृतीयम् उदाहरणं चतुरवत्तहोमादिकं। चतुरवत्तहोमः इति कश्चन वर्तते। चतुरवत्त इत्युक्ते अवत्त नाम अवदानसंस्कारविशिष्टः, अवत्तः इति शब्देन उच्यते। अवत्तशब्देन अवदानसंस्कारविशिष्टः उच्यते। अवदानं नाम किम्? अवदानं नाम बृहतः द्रव्यराशेः पृथक्कृत्य लघुभागस्य स्वीकरणम् अवदानम् इति उच्यते। पश्यतु, जुहुः इति किञ्चित् पात्रविशेषः भवति, दर्वीरूपः। जुह्वां स्रुवेण एकवारम् आज्यं स्थाप्यते, अनन्तरं स्रुवं स्थापयित्वा द्विवारं पुरोडाशः तत्र स्वीकृत्य स्थाप्यते। द्विवारं पुरोडाशस्य स्वीकरणं, पुनः एकवारम् आज्येन अभिघारणम्, इदं चतुरवदानं भवति। एकवारम् आज्यं, तद् उपस्तरणम् इति उच्यते। प्रथमवारम् आज्यस्वीकरणम् उपस्तरणम् इति नाम्ना उच्यते। द्विवारं हविषः स्वीकरणं। हविषः नाम अत्र हविः पुरोडाशः, अत्र पुरोडाशः हविर्भवति। तर्हि हविषः द्विवारम् अवदानं, पुनः सकृद् अभिघारणम्, एकवारम् अभिघारणम् इति आहत्य चतुर्वारं स्वीकृतं किल जुह्वाम्। अनन्तरं जुहुः अस्मिन् हस्ते स्वीकृत्य आश्रावय इति अध्वर्युः आज्ञां ददाति। होता पुरोणुवाच्यां याज्यामन्त्रं च पठति। पठित्वा वौषट् इति समापयति। तद् वषट्कारसमये अयम् अन्तः अग्नौ अध्वर्युः प्रक्षेपः। मन्त्रः तावत् यजमान अध्वर्युः जुह्वां चतुरवदानं कृत्वा अस्य अनुमतिम् आज्ञां ददाति होतुः मन्त्रपाठनार्थं। होता मन्त्रं वाचयति। वषट्कारं यदा वदति, मन्त्रं समाप्य वौषट् इति वदति, सः वषट्कारः इति। वषट्कारे अध्वर्युः अग्नौ प्रक्षिपति। तस्मिन्नेव समये वषट्कारोत्तरं यजमानः किं करोति, सः यागे या देवता तां देवतां चतुर्थ्यन्तशब्देन उक्त्वा, इदानीम् अग्निः देवता इति चिन्तयामः, आग्नेयः पुरोडाशः, अग्नये इदं न मम इति मनसा तत् त्यजति। किं त्यजति? अध्वर्युना यः पुरोडाशः चतुरवदानसंस्कृतः, पुरोडाशः यः स्थापितः, तं पुरोडाशं सर्वमपि त्यजति सः। कः? यजमानः। अयं पुरोडाशः अग्नये न मम इति। किन्तु सर्वस्य पुरोडाशस्य अग्नौ प्रक्षेपः न क्रियते। चतुरवदानसंस्कृतस्यैव, चतुरवदानेपि अवदानद्वयं अवदानद्वयमेव पुरोडाशस्य। अवगतं वा? तर्हि किन्तु त्यागं तावत् सर्वस्यापि पुरोडाशस्य त्यागं करोति यजमानः। किन्तु अग्नौ प्रक्षेपः कस्य भवति? चतुरवत्तद्रव्यस्य। तत्रापि चतुरवत्तद्रव्ये पुरोडाशस्य अवदानद्वयमेव अस्ति। सर्वस्य पुरोडाशस्य त्यागं करोति यजमानः इति एवं रीतिः। इदं मनसि धृत्वैव अग्रे पठितुं शक्यते, नो चेत् क्लेशः भवति। इदानीं चतुरवत्तस्य अग्नौ प्रक्षेपः यः वर्तते, सः प्रतिपत्तिः इति उच्यते।
किं चतुरवत्तद्रव्यस्य अग्नौ यः प्रक्षेपः सः प्रतिपत्तिः इति उच्यते। प्रतिपत्तिः नाम किम्? उपयुक्तस्य विहितदेशे प्रक्षेपः। एवमेव खलु पठितं कृष्णविषाणाप्रासनस्य, एवम् इडाभक्षणस्य प्रतिपत्तिः इति तु अवगन्तुं शक्यते। कुतः? सर्वोपि प्रयोगः समाप्तः। प्रायेण पुरोडाशम् उपयुज्य यद्यद् कर्तव्यं तत्सर्वं समाप्तम्। अनन्तरं हुतशेषं भक्षयन्ति, प्रतिपत्तिः सम्यक्। किन्तु प्रधानयागः एव न समाप्तः चतुरवत्तहोमकाले। प्रधानयागः एव न समाप्तः। कुतः? सः वषट्कृते जुहोति। वषट्कारोत्तरक्षणे अध्वर्युः होमं करोति नाम अग्नौ त्यजति। तस्मिन्नेव समये यजमानः इदं न मम इति वदति। इदं न मम खलु यागः, देवतोद्देशेन द्रव्यत्यागः खलु यागः। तर्हि यागकाले एव अयम् अग्नौ प्रक्षेपः क्रियमाणः वर्तते। होमः यागकाले एव क्रियमाणः वर्तते। यागे उपयुक्तं चेदेव खलु प्रतिपत्तिः। उपयुक्तस्य खलु संस्कारः प्रतिपत्तिः। उपयुक्तं न, उपयुज्यमानं वर्तते, उपयोगः क्रियमाणः वर्तते इति स्थिते प्रतिपत्तिः इति कथम् इति शङ्का। ननु इडाभक्षणस्य सम्यक्, इडाभक्षणे प्रतिपत्तिः इति वदति भवान्, सम्यक् इति वदति। प्रधानयाग उपयुक्त इडा नाम पुरोडाशः, प्रधानयागे सः उपयुक्तः। तथा च आकीर्णकरः सञ्जातः। आकीर्णकरः नाम अस्य अग्रे उपयोगः नास्ति, वृथा तिष्ठति इत्यर्थः। आकीर्णकरपुरोडाशद्रव्य प्रक्षेपात्मकत्वं वर्तते। इडाभक्षणं प्रक्षेपात्मकं। कुत्र प्रक्षिप्यते? मुखे प्रक्षिप्यते। अतः आकीर्णकर स च पुरोडाशः नाम यस्य पुरोडाशस्य मुखे प्रक्षेपः क्रियते सः आकीर्णकरः। आकीर्णकरः नाम यस्य उपयोगः इतः परं नास्ति, वृथा तिष्ठति। इदानीम् अत्र इङ्क् समाप्तम् इति चिन्तयतु। इदम् अहम् अत्र स्थापयामि चेत् आकीर्णकरमिदम्, आकीर्णकरमेव, अस्य उपयोगः नास्ति, कुत्रचित् प्रक्षेपणीयं। तत् वेदे तावत् विहितदेशे प्रक्षेपः प्रतिपत्तिः इति उच्यते। आकीर्णकरपुरोडाशद्रव्यप्रक्षेपात्मकत्वात् प्रतिपत्तित्वं युक्तं। तत्र इडाभक्षणे प्रतिपत्तित्वं युक्तं। होमस्य तु इदानीं चतुरवत्तहोमः एव प्रतिपत्तिः इति भवान् वदति। होमस्य तु याग उपयुक्तद्रव्यसंस्कारकत्वाभावात् होमस्य याग उपयुक्त, कुतः याग उपयुक्तं न, यत्समये अध्वर्युः अग्नौ प्रक्षिपति तत्समये एव सः त्यजति। इदं न मम इति यजमानः त्यजति, स एव यागः। याग उपयुक्तद्रव्य संस्कारकत्वाभावात् कथं प्रतिपत्तित्वं? याग उपयोगः न समाप्तः, उपयोगः क्रियमाणः अस्ति, प्रधानयागः चलति। तत्समये सः अग्नौ अध्वर्युः प्रक्षिपति। कथं प्रतिपत्तित्वं? होमस्य यागसमानकालीनत्वेन पश्यतु, होमः यागः इति द्वयोः भेदः वर्तते। होमः नाम अत्र यागः नाम कः? देवतोद्देशेन द्रव्यत्यागः। तं यागं कः करोति? यजमानः करोति। इदं न मम इति यजमानेन खलु कर्तव्यम्। अयं पुरोडाशः कस्य द्रव्यं? यजमानस्य द्रव्यं, न तु अध्वर्योः। अध्वर्युः तावत् यागे ऋत्विग्रूपेण आगतः, यजमानेन वृतः, सः यागस्य उपकारं करोति। अतः त्यागः यजमानेन क्रियते। यस्मिन् काले क्रियते तस्मिन् काले होमः नाम अग्नौ प्रक्षेपः। अत्र होमः नाम अग्नौ प्रक्षेपः। यागः इदं न मम इति उद्देशत्यागः। अवगतं वा? यागसमानकालीनत्वेन होमसंस्कार्यस्य चतुरवत्तादेः, होमसंस्कारेण कः संस्कार्यः? चतुरवत्तभागः। चतुरवत्तस्य खलु प्रक्षेपः प्रतिपत्तिः। चतुरवत्तादेः उपयुक्तत्वं न, उपयुक्तत्वं नाम यस्य उपयोगः समाप्तः सः खलु उपयुक्तः। इयं लेखनी मया उपयुक्ता इति कथं? वेदे उपयुक्तभागः मया अधीयते इति, अन्येषां भागानाम् उपयोगः नास्ति, मम उपयोगः तावत् उदकशान्तिभागस्य वा इति भवन्तः वदन्ति किल। उपयुक्तभागः अधीतः इत्यस्य कः अर्थः? यागादिबोधकवाक्यानि वेदवाक्यानि न अधीयन्ते, कुतः? मम उपयोगः नास्ति।
कुत्र उपयोगः अस्ति? रुद्रं चमकम् इत्यादि भागे एव उपयोगः अस्ति इति खलु भवन्तः वदन्ति। उपयुक्तः नाम अयमेव सः अर्थः। होमसंस्कार्यस्य चतुरवर्तादेः उपयुक्तत्वाभावात् इति चेत् तदानीं शङ्का। तथा च उपयुक्तः नास्ति किल, यजमानः यागं कुर्वन् अस्ति, तत्समये एव अध्वर्युः क्षिपति, तर्हि उपयुक्तस्य क्षेपणं न इदम्, उपयुज्यमानस्य क्षेपणं खलु। प्रतिपत्तिलक्षणं किम् उक्तम्? उपयुक्तस्य विहितदेशे प्रक्षेपः, उपयुज्यमानस्य न। उपयुज्यमानः अस्ति, उपयोगसमकाले प्रक्षेपं कृत्वा प्रतिपत्तिः इति कथं वक्तुं शक्यते? उपयोगानन्तरं प्रक्षेपः क्रियते चेदेव खलु प्रतिपत्तिः इति शङ्का। अत्र आहुः, अत्र समाधानम् एवं वदन्ति, उपयुक्तसंस्कारमात्रं प्रतिपत्तिः न तु प्रधानयागोपयुक्तत्वं। मया किम् उक्तम्? उपयुक्तस्य विहितदेशे प्रक्षेपः प्रतिपत्तिः इति उक्तं, प्रधानयागे उपयुक्तस्य इति उक्तं वा? न। कथञ्चित् उपयोगः कृतः चतुरवर्तभागस्य। कथम् उपयोगः कृतः? अवदानसंस्कारेण उपयोगः कृतः किल, प्रतिपत्तिः अस्ति इति समाधानं। न तु प्रधानयागोपयुक्तस्य। तथा सति पशोः अन्यत्र क्लेशः अस्ति। पशुयागः वर्तते। पशुयागः नाम अजः, तत्र तम् उपयुज्य यागं कुर्वन्ति किल। पशुः इति तमिळ् पशुः न, पशुशब्देन प्राणिः इति स्वीकर्तव्यः। तत्र कृष्ण अजः वर्तते किल, सः पशुयागे द्रव्यं भवति। इदानीं पशुयागे द्रव्यम् इत्युक्तौ तस्य विशसनं कर्तनं कृत्वा 11 अवयवानाम् अवदानं कुर्वन्ति। वपा, हृदयं, जिह्वा, वक्षः, एवं रीत्या पशोः अवयवान् स्वीकृत्य तान् तत्र वपां तावत् वपाहोमं वपायागः तावत् अपक्वस्यैव वपा इति तत्र लङ्ग्स् इति उच्यते खलु, तदुपरितनः लेयर् विशेषः वपा इति शब्देन उच्यते, तस्य तावत् तथैव होमः क्रियते। अन्येषां हृदयाद्यवयवानां पाकं कृत्वा पक्वस्य अग्नौ आहुतिरूपेण त्यागादिकं क्रियते इति एवं रीतिः वर्तते। तत्र विशसनानन्तरं, विशसनं नाम कर्तनं कृत्वा वपाहृदयादि उद्धरणकाले, वपाहृदयादिकम् उद्धरन्ति, तत्र शरीरात् उद्धरन्ति किल। उद्धरणकाले किं कर्तव्यं? लोहितशकृत् निरसनस्य, तत्र कर्तनं कृत्वा अन्तः अवयवान् स्वीकुर्वन्ति, अन्तः विद्यमानान् अवयवान् स्वीकुर्वन्ति। तदानीं लोहितं नाम रक्तं, शकृत् नाम अमेध्यम्, इदं सर्वम् अन्तः भवति खलु, प्राणिनः अन्तः, तत्सर्वं निरसनीयं भवति। इयं प्रतिपत्तिः। उपयुक्तः नाम इति नास्ति, उपयोगः इतः परमेव यागः भविष्यति, किन्तु लोहितशकृन्निरसनम् इति उच्यते किल, तद् प्रतिपत्तिः इति उच्यते। तर्हि प्रधानयागसमाप्त्यनन्तरमेव प्रतिपत्तिः इति न, प्रधानयागे उपयोगः इतः परमेव भविष्यति पशोः, किन्तु पशुः तावत् साक्षादेव द्रव्यं, पूर्णः अपि पशुः द्रव्यं, किन्तु उद्देश्यत्यागः होमः इत्यादिकं स्वीकृत अवयवानामेव। तर्हि रक्तांशस्य इत्यादीनां तत्र निरासः यः क्रियते सः प्रतिपत्तिः इति उच्यते। अवगतं वा? वपाहृदयाद्युद्धरणकालकर्तव्य लोहितशकृन्निरसनस्य प्रतिपत्तित्व अभावप्रसङ्गात् एवं प्रधानयागे उपयुक्तं चेदेव प्रतिपत्तिः इति उच्यते चेत् अत्र प्रतिपत्तित्वं न सम्भवति। कुतः? यागोपयुक्तद्रव्यप्रक्षेपरूपत्वाभावात्। इदं यागोपयुक्तद्रव्यस्य प्रक्षेपः न, लोहितशकृत्, यागे उपयोगः एव नास्ति लोहितशकृदादीनां, किन्तु किं वक्तव्यं? विशसनेन उपयुक्तस्य पशु अवयवस्य लोहितस्य निष्कासनं प्रतिपत्तिः इति वक्तव्यम्। अवदानेन संस्कारः तावत् 11 अवयवानाम् इति अत्र रीतिः। प्रतिपत्तित्वाभावप्रसङ्गः यागोपयुक्तद्रव्यप्रक्षेपरूपत्वाभावात्। तथा एवं कृष्णविषाणाप्रासनस्यापि प्रतिपत्तित्वं न स्यात्। पश्यतु, कृष्णविषाणां प्रास्यति इति अस्ति, मया उक्तं किल एकं। कृष्णविषाणा इति यजमानेन दीक्षितेन कण्डूयनार्थम् उपयुज्यते। दक्षिणादानं माध्यन्दिनसवने वर्तते, किन्तु तृतीयसवनेपि यागः भविष्यति,
किन्तु दक्षिणादानानन्तरं कृष्णविशानाप्रासनं क्रियते किल प्रधानयागे अस्य उपयोगः एव नास्ति कृष्णविशानाम् उपयुज्य प्रधानयागः क्रियते वा सोमरसम् उपयुज्य एव कृष्णविशानाप्रासनं क्रियते कृष्णविशानाप्रासनं यागे कथम् उपयुज्यते नाम यागाङ्गः यजमानः यागाङ्गं यजमानः यजमानस्य वेषद्वयं कर्तृत्वेन अङ्गं यागस्य यागजन्यफलस्य भोक्ता इति कृत्वा यागस्य प्रधानं यत् फलं तदपेक्षयापि प्राधान्यं यजमानस्य वर्तते इति यजमानस्य अङ्गत्वमपि वर्तते प्राधान्यमपि वर्तते इति शास्त्रेणैव अङ्गीकृतं तर्हि कर्तृत्वेन यागे सः उपयुज्यते यागाङ्गं भवति किल तदानीं तस्य कृष्णविशानया कण्डूयनम् इति कश्चन नियमः विहितः तदर्थं कृष्णविशानायाः उपयोगः न तु प्रधानयागे कृष्णविशानायाः साक्षात् उपयोगः इति कृष्णविशानाप्रासनस्यापि प्रतिपत्तित्वं न स्यात् तर्हि अत्रापि प्रतिपत्तित्वं नास्ति इति वक्तव्यं तथा न प्रतिपत्तित्वमेव कृष्णविशानाप्रासनस्यापि अतः यत्र क्वचन उपयोगमात्रं विवक्षितं यत्र कुत्रचित् उपयोगः अस्ति चेत् उपयुक्तस्य विहितदेशे प्रक्षेपः प्रतिपत्तिः न तु यागे प्रधानयागे इत्यादि विशेषणं तत्र प्रतिपत्तिलक्षणे दातव्यं यत्र क्वचित् उपयोगस्तु अत्रापि अस्ति अत्रापि नाम अत्र इत्युक्तौ चतुरवत्तहोमे यत्र शङ्का कृता तत्रैव यत्र क्वचित् उपयोगः वर्तते कथं वपाहृदयादि उद्धरणेन उपयुक्तस्य पशोः वपाहृदयादि उद्धरणं क्रियते किल तादृश उद्धरणार्थं पशोः उपयोगः कृतः उपयुक्तस्य पशोः सम्बन्धिनः तादृशपशुसम्बन्धी किं शकृल्लोहितस्य शकृतलोहितम् इत्यादिकं तद् आकीर्णकरं वर्तते आकीर्णकरस्य प्रतिपत्त्यपेक्षत्वात् प्रतिपत्त्यपेक्षा वर्तते इति एवं यथा कथञ्चित् उपयोगः होमस्थलेपि अस्ति चतुर्वत्तहोमस्थलेपि अस्ति तथा हि प्रतिपत्तिः त्रिधा प्रधानोत्तरकाल प्रधानसमकाल प्रधानपूर्वकाल च इति प्रतिपत्तिः त्रिविधा प्रधानसमकाल प्रधानपूर्वकाल इत्यादि प्रधानोत्तरकाल प्रधानसमकाल प्रधानपूर्वकाल इति तत्र आद्या इडाभक्षणादिका प्रधानोत्तरकाल प्रधानयागः समाप्तः अनन्तरं शेषस्य हुतशेषस्य पुरोडाशस्य भक्षणं क्रियते इति प्रधानानन्तरं क्रियते प्रधानोत्तरकाल प्रतिपत्तिः द्वितीया होमादिका प्रधानसमकाले क्रियते तथा हि कथं प्रधानसमकाले मया इदानीम् आदौ पाठस्य आरम्भे किञ्चित् उक्तं किल अध्वर्युः भवति होता यजमानः त्रयः भवन्ति कदा होमः क्रियते कथम् अवदानं क्रियते इत्यादिकम् उच्यते किल ब्राह्मणः नाम ब्राह्मणः एव अध्वर्युः होता एते ब्राह्मण ब्रह्मा ब्राह्मणः न ब्रह्मा ब्रह्मा इति ऋत्विक् विषये उच्यते खलु ब्रह्मा ऋत्विजः ब्राह्मणः एव भवन्ति यजमानः कदाचित् क्षत्रियोपि वैश्योपि भवितुमर्हति ऋत्विजः तावत् ब्राह्मणः एव पश्यन्तु अत्र तत्र चतुरवत्त तथा हि दर्शपूर्णमासप्रकरणे श्रूयते दर्शपूर्णमासप्रकरणे एवमस्ति सकृदुपस्तृणाति द्विर्हविषः अवद्यति एकं क्षणम् अत्र समापयितुं शक्यते वा पश्यामि अत्र बहु वक्तव्यमस्ति अत्र समापयामः वयं समाप्य श्वः पठामः वा पठामः किञ्चित् पठित्वा समापयामः प्रधानसमकालां प्रतिपत्तिं समापयामः तथा दर्शपूर्णमासप्रकरणे श्रूयते किं केचन विधयः सन्ति सकृद् उपस्तृणाति सकृद् नाम एकवारम् उपस्तृणाति नाम उपस्तरणं कर्तव्यम् उपस्तरणं नाम किं जिह्वाम् आज्यस्वीकरणम् उपस्तरणम् इति उच्यते अनन्तरं द्विर्हविषः अवद्यति अवदानं नाम बृहतः द्रव्यस्य सकाशात् लघुभागस्य पृथक् कृत्य स्वीकरणम् अवदानम् इति उच्यते द्विर्हविषः अवद्यति हविषः सकाशात् द्विः अवद्यति द्विवारम् अवदानं कर्तव्यम् इति द्विवारं स्वीकृत्य स्थाप्यते अनन्तरं सकृद् अभिघारयति अभिघारणं नाम आज्यम् उपरि स्थाप्यते चेत्
आज्यस्य उपरि स्थापनक्रिया अभिघारणक्रिया इति उच्यते। सकृद् अभिघारयति चतुरवत्तं जुहोति इति चत्वारि वाक्यानि। अत्र चतुरवत्तं जुहोति इति वाक्यं स्वीकृत्य विचारयामः। चतुरवत्तवाक्ये होमानुवादेन चतुरवत्तद्रव्यं तत्साधनत्वेन न विधीयते। होमार्थं चतुरवत्तद्रव्यं साधनम् इति न। चतुरवत्तं जुहोति इति वाक्यस्य कः अर्थः? होमस्य साधनतया चतुरवत्तद्रव्यं विधीयते इति नास्ति। तर्हि किं? होमस्य अप्राप्तत्वेन अनुवाद असम्भवात्। होमः एव नास्ति, अत्र यागः खलु प्रचलति, होमः एव नास्ति अत्र इति उच्यते। तदानीं प्रश्नः, यागः होमः सर्वं समानमेव खलु इति। न च यदाग्नेयवाक्यात् होमप्राप्तिः, यदाग्नेयः अष्टाकपालः इत्यत्र तेन वाक्येन होमः न प्राप्तः, याग एव प्राप्तः। तद्वाक्यस्य यागविधायकत्वात्। न च यागहोमयोरभेदः, होमः यागः सर्वं समानम् इत्यपि न। कुतः? देवतोद्देशेन द्रव्यत्यागस्य यागशब्दार्थत्वात्। यागः नाम देवतोद्देशेन द्रव्यत्यागः। प्रक्षेपविशिष्टस्य यागस्य होमशब्दार्थत्वात्। होमः नाम प्रक्षेपविशिष्ट देवतोद्देशेन द्रव्यत्यागः होमः। यागः देवतोद्देशेन द्रव्यत्यागः, तत्र प्रक्षेपः अङ्गं, प्रक्षेपः यागस्य अङ्गं। किन्तु होमे देवतोद्देशः, द्रव्यत्यागः, प्रक्षेपः इति तिसॄणां क्रियाणां समप्राधान्यम् इदम् एवम् अवगच्छन्तु। देवतोद्देशक्रिया, द्रव्यत्यागक्रिया इति क्रियाद्वयम्। अस्य क्रियाद्वयस्य होमः अङ्गम्। अस्य क्रियाद्वयस्य प्रक्षेपः अङ्गम् इति चेत् सः यागः। अस्य क्रियाद्वयस्य प्रक्षेपः अङ्गम् इति चेत् यागः। तिस्रः अपि क्रियाः समप्राधान्यं प्राप्नुवन्ति। तिस्रः क्रिया नाम देवतोद्देशक्रिया, द्रव्यत्यागक्रिया, प्रक्षेपक्रिया। तिसॄणामपि क्रियाणां समप्राधान्यं यत्र सः होमः इति अस्ति। तत्र आग्नेयचोदनया, चोदना नाम विधिवाक्यम्, आग्नेयचोदनया यागस्य प्राप्तत्वेपि, यागः प्राप्तश्चेदपि प्रक्षेपस्य शक्त्या अप्राप्तत्वेन, प्रक्षेपः शक्त्या न प्राप्तः इति अनुवादः कर्तुं न शक्यते। प्राप्तस्य खलु अनुवादः, मानान्तरप्राप्तस्य पुनः कथ्यमानत्वं खलु अनुवाद्यत्वं, तदत्र नास्ति। किन्तु तर्हि किम्? उपस्तरण द्विरवदान अभिघारणवाक्यैः प्राप्तं यत् चतुरवत्तद्रव्यं, चतुरवत्तं तदुद्दिश्य तत्संस्कारत्वेन प्रक्षेपः जुहोति इत्यनेन विधीयते। चतुरवत्तस्य प्रक्षेपः जुहोति इत्यनेन विधीयते। चतुरवत्तं जुहोति इति वाक्ये। स च संस्कारः प्रतिपत्तिरूप एव। उपयुक्तस्य प्रतिपत्तिः, अवदानसंस्कारेण उपयुक्तं तस्य प्रतिपत्तिः। अग्नये जुष्टम् अभिघारयामि इत्यादि निर्देशैः यागाङ्गभूत अग्न्यादिदेवतार्थतया, यागाङ्गम् अग्निः, अग्निदेवतार्थतया उपयोगः समाप्तः। कथम्? अग्नये जुष्टम् अभिघारयामि इति अस्ति। अग्नये यज्जुष्टं हविः तस्य अभिघारणम् अहं करोमि इति यथा कथञ्चित् उपयुक्तस्य केनचित् प्रकारेण अभिघारणे उपयुक्तं तस्य पुरोडाशस्य प्रतिपत्त्यपेक्षा अस्ति। तदवयवद्व्यवधानकर्मकप्रक्षेपस्य, तदवयवं नाम पुरोडाशस्य अवयवः, सर्वस्यापि पुरोडाशस्य अग्नये निर्वापः कृतः, अग्नये अभिघारणं कृतं। ततः व्यवत्तभागः यः वर्तते, द्विवारम् अवदानं कृतः, नाम अवदानेन संस्कृतः भागः, तस्य प्रक्षेपः भवति। पुरोडाशस्य प्रतिपत्त्यपेक्षया तदवयव व्यवधानकर्मक प्रक्षेपस्य प्रतिपत्तिकर्मत्व औचित्यात्। स च संस्कारः प्रधानसमकालः। अयं संस्कारः प्रधानकाले एव क्रियते। कथं? होमो हि वषट्कृते जुहोति इति विधानात् वषट्कारो उत्तरक्षणे अध्वर्युकर्तव्यः, अध्वर्युणा कर्तव्यः। होमः वषट्कारं करोति होता, तदुत्तरक्षणे अध्वर्युः होमं करोति। यागोपि तस्मिन्नेव क्षणे वषट्कृते यागः कर्तव्यः। किमिति? उद्देशत्यागः। अयं भागः अग्नये न मम इति।
तस्मिन्नेव क्षणे यागस्य स्मरणार्थेन वषट्कारेण स्मारितः नाम वषट्कारः एव यागं स्मारयति यजमानस्य कृते स्मारितः सन् यजमानेन अनुष्ठेयः इदं न मम इति यागः तयोः यौगपद्यसम्भवात् संभवः नाम युगपत् एकस्मिन् समकाले तयोः यागहोमयोः सम्भवः वर्तते तदिदं सर्वप्रधानाधिकरणवार्तिके स्थितं सर्वप्रधानाधिकरणमिति पूर्वमीमांसायाः तृतीयाध्याये चतुर्थपादे अस्ति तत्र वार्तिके एवं स्थापितम् इदं प्रधानसमकालाप्रतिपत्तिः प्रधानपूर्वकालाप्रतिपत्तिः तदपि समापयामः शकृत् संप्रविध्यति लोहितं निरस्यति शकृत् इति शकृत् संप्रवेधनलोहितनिरसने संप्रवेधनं नाम कश्चन संस्कारविशेषः शकृत् तस्य दूरीकरणं लोहितं निरस्यति नाम लोहितनिरसनम् इदं सर्वं प्रधानयागः न आरब्धः पशुयागः इतः परमेव भविष्यति विशसनसमये क्रियते इति कृत्वा प्रधानपूर्वकाल इदमपि पशावनालम्भात् लोहितशकृतोरकर्मत्वम् इति पूर्वमीमांसायां चतुर्थाध्याये कस्मिंश्चित् अधिकरणे पशावनालम्भादिति सूत्रं लोहितशकृतोरकर्मत्वम् इति सूत्रं जैमिनिसूत्रं तत्र इदं स्थितम् इति एवं रीत्या प्रतिपत्तिकर्मणः विषये विचारः समाप्तः इतोपि उपयोक्ष्यमाणसंस्कारः अपि अनेकविधः इति तत्र प्रतिपत्तिरपि अन्तर्भवति कदाचित् इति आगमिष्यति तद् श्वः पठामः सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरुनधिगतार्थां भजे